संलेता छात्रा भवताम समक्षम चतुर्थ पाठम ग्रहणम भागना इति समुपस्थापयामि। अस्य भागण ज्ञानस्य किं प्रयोजनम् किं वा उद्देश्यम्। वस्तुतः भागण ज्ञानम बिना ग्रहादिनाम ज्ञानम न कर्तुं शक्यते। भ नाम नक्षत्रम गणः नाम समूहः, भम नक्षत्रम गणः समूहः, नक्षत्राणाम समूहः भगणः। तो नक्षत्राभिप्रायेण अश्विन्यादितः रेवत्यन्तं यावत् यावन्मितेन कालेन जः ग्रहः भोगं करोति तदेव तस्य भगण इति कथ्यते। भगण भोगकालः प्रत्येकस्य भिन्नः भिन्नः कक्षा भेदत्वा। अतेव भगण ज्ञाने दक्षता कथम स्यात्। एतदर्थं तु वेदनैपुण्यमपेक्षते। वेदनैपुण्यं विना कस्यापि ग्रहस्य भगण ज्ञानं न भवितुमर्हति। भगण ज्ञानं विना ग्रहादीनां ज्ञानमपि न कर्तुं शक्यते। जतस्तु वयं भूपृष्ठे निवसामः, अयं भूगोलः सौरमण्डलस्य एकः भागः, सौरमण्डलोपि नक्षत्रमण्डलस्य एकः भागः वर्तते। अतएव नक्षत्राणां बोधं विना सूर्योपि एकं नक्षत्रमेव अस्ति, आदित्यसंज्ञक नक्षत्रम्। अतएव भगणानुरोधेन वयं पृथिव्यां किमपि कालगणनं शुभाशुभ ज्ञानं वा कुर्मः। कथितमपि कि शुभाशुभ फलज्ञानं ज्योतिषशास्त्र प्रयोजनम्। तो भगणादीनां ज्ञानेपि इदं प्रयोजनमस्ति कि भगण ज्ञानं विना ग्रहादीनां ज्ञानं न स्यात्, ग्रह ज्ञानं विना यथार्थ प्रभावादीनां ज्ञानं न स्यात्। स्पष्टाधिकारस्यादौ भास्करेण निरूपितं कि यात्रा विवाहोत्सव जातकादौ खेटैस्फुटैरेव फलस्फुटत्वं स्यात् प्रोच्यते तेर नभस्त्राणां स्फुटक्रिया दृग्गणितैक्यक्रिया इत्यनेन विभाति यत् यात्रा विवाह उत्सव जातकादिषु यदि ग्रह ज्ञानं न स्यात्, स्पष्टग्रहस्य ज्ञानं न स्यात्, तदा एभिः सम्बद्ध सूक्ष्म फलानामपि ज्ञानं न भवितुमर्हति। परन्तु यदि वस्तु तत्व दृष्ट्या विचार्यते तर्हि प्रतिभाति कि वस्तुतः स्पष्टाधिकारान्तं स्पष्टक्रियया जः ग्रहः समायाति सत्व स्थानाभिप्रायिको भवति। स्थानाभिप्रायिकः ग्रहः न दृश्यते पार्थिव बिम्बस्य भावात्। विमण्डले पार्थिव बिम्बादिकं भवति, तस्य आनयनं तु अन्यथा क्रियते। एतदर्थं त्रिप्रश्नादारभ्य पापान्तं उदयास्तान्तं यावत् यावन्तः तृष्टिसंस्काराः क्षत्रिसंस्काराः वा सन्ति ते संस्काराः यदा क्रियन्ते तदैव ते दृग्गणितिक्यं प्राप्नुवन्ति। तर्हि कथं भास्करेण निरूपितं कि स्फुटक्रिया यद् दृग्गणितैक्यक्रिया, तर्हि दृग्गणितैक्यं नाम किम्? स्थानाभिप्रायिकस्य ग्रहस्य दृग्गणितैक्यं कीदृशं वर्तते? तत्र बिम्बस्य अस्तित्वं तु न भवति, परन्तु प्रभावशास्त्रेण अस्य कथं सम्बन्धः? एतदर्थं तु एकं प्रमाणम् अस्ति कि वस्तुतः वैदिकानां नक्षत्रेषु प्रसक्तिः। वयं जानीमः यत् सूर्यप्रकाशेन सर्वे सौरमण्डलीयावयवाः प्रकाशिताः भवन्ति। अतएव सूर्यस्य प्रकाशः ग्रहमाध्यमेनापि पृथिव्यां समायान्ति। अतएव नक्षत्रमूलेन ग्रहान् संयोज्य प्रभावशास्त्रस्य सिद्धान्ताः प्राचीनैः निरूपिताः। अयमेव हेतुः वर्तते यदा स्थानाभिप्रायिकस्य ग्रहस्य महत्त्वं प्रभावशास्त्रे स्वीक्रियते। अन्यथा संहितायां तु प्रतिबिम्बस्यापि महत्त्वम् अस्ति। चक्षुषा ग्रहणादिषु चक्षुषदृष्टस्यैव प्राधान्यम् अस्ति। अतएव एतदर्थं तु प्रथमतः भगण ज्ञानस्य प्रयोजनं भवति। यदि स्पष्टग्रह ज्ञानं वेदेन क्रियते, परन्तु वेदेन भगण ज्ञानं कथं वा कर्तुं शक्यते?
यतस्तु सामानार्थक शब्दानां ज्ञानं भविष्यति गणितक्रियायाः यथार्थ ज्ञानं भविष्यति एवं मध्यमग्रहाणां आनयनं सारल्येन कर्तुं शक्यते परन्तु वस्तुगत्या कश्चित् मध्यम ग्रहः न भवति खगोले खगोले स्पष्ट ग्रहस्य अस्तित्वं भवति वेदेन यस्य ग्रहस्य वयं दर्शनं कुर्मः वस्तुतः तस्य स्फुटत्वं वर्तते न तु मध्यमत्वं तर्हि मध्यम भगणः कथं प्राचीने पठिता भगण शब्द से परिभाषा तो विद्यते कि पौष्णान्ते भगण स्मृतः अर्थात अश्विनी आदितः रेवत्यन्तं यावत् भगण पूर्ति कालः तदेव भगण रूपेण वर्तमान रूपेण वा निरूप्यते अतएव भगण शब्द नक्षत्र पद वाचक गण समूह इत्यर्थ अतएव भगण ज्ञानम अत्र अभिष्टं वर्तते ग्रहादि ज्ञाने नहीं केवलम ग्रहादि ज्ञाने अपितु काला वायवानाम तथा ग्रहस्य पिंडांडानाम सर्वेषां तत्वानां पदार्थानां च ज्ञानं भगणानुरोधेन भवति अतएव भगण ज्ञानस्य महत्त्वं विद्यते वस्तुतः भगण शब्दस्य अर्थः भानां नक्षत्राणां गण इत्यर्थः अस्मिन् परिमिते अपरिमिते गगनमण्डले असंख्य नक्षत्राणि सन्ति तर्हि सर्वेषां नक्षत्राणां अत्र ग्रहणं न कथं क्रियते तो वस्तुतः अत्र सूर्य भ्रमण मार्ग चंद्र भ्रमण मार्ग अनुसृत्य मध्यवर्ती नक्षत्राणामेव ग्रहणं भवति तदेव कालनर रूपेण स्वीकृतं वर्तते बृहज्जातके लघुजातके वराहमिहिरेण निरूपितमपि कि शीर्ष मुख बाहु हृदयोदराणि कटिबस्ति गोज संज्ञानि ऊर्जानुजंघे चरणाविति राशियो जाद्याः कारणरस्य वैवान् पुरुषाणां चिन्तयेत् प्रसवकाले सरसद ग्रह संयोगात् पुष्टा सुपद्रवास्ति च अतएव कार नर रूपेण राशि चक्रमेव गृह्यते कार नर रूपेण राशि चक्रमेव गृह्यते कार नर सापेक्षत्वात् ग्रहाणां तदनुरोधेन सापेक्षिकत्वेन निष्पत्त्या च यदा काल चक्रानुरोधेन ग्रह संचरते तदा तेषां स्थानादीनां ज्ञानं वयं कुर्मः एवमेव उदयास्तादीनां ज्ञानमपि पृष्ठानुरोधेन कुर्मः एतत् सर्वं तदा भवति यदा प्रथमतः मध्यवयवानां ज्ञानं भवेत् परन्तु कश्चित् मध्यावयवः नास्ति कुत्रापि गोले स्फुटत्वेन सर्वेषां तर्हि कथं मध्यावयवः प्राचीने साधितः एतदर्थम् एकः आधारः वर्तते भचक्रमिति भचक्रस्य भोगः भगण इति कथ्यते तो भचक्रम नाम किम् अश्विन्यादि रूपम् नक्षत्राणां रूपम् अश्विन्यौ व्याप्तम् नक्षत्राणां रूपम् अश्विन्यादिषु व्याप्तम् इति वैदिक संकेतेन ज्ञायते कि वस्तुतः भचक्रस्य आरम्भः भगणस्य आरम्भः अश्विन्यादितो भवति सौरकारेणापि पौष्णान्ते भगण स्मृत इति निरूपणं कृतम् अत्र विकलानां कलासस्त्या तत्सस्त्या भाग उच्यते तत्रिसत्रिंशता भवेद्राशिः भगणः द्वारसैवते इत्यनेन द्वारसराशीनां भगणः कथ्यते एकस्मिन् भगणे द्वारसराशयो भवन्ति प्रतिराशौ त्रिंशदंशाः भवन्ति प्रतिअंशे षष्टिकलाः भवन्ति एवं प्रतिकलायां षष्टिविकलाः एवं प्रतिविकलायां षष्टिप्रतिविकलाश्च वर्गीकरणं क्षेत्र विभागस्य प्राचीनैः कृतः अतएव भगणपूर्ति कालः केन रूपेण भवति नक्षत्रं तु नक्षत्राणि तु सर्वोपरि विद्यन्ते तत्र मध्यवर्ती नक्षत्राणां क्रान्तिवृत्तमिति संज्ञा क्रान्तिवृत्तं बी कदम्बात् नवतंशेन कृतं वृत्तं क्रान्तिवृत्तं मन्यते ध्रुवात् नवतंशेन कृतं वृत्तं नाडीवृत्तं मन्यते अतएव नाडीवृत्तात् चतुर्विंशति अंश प्रमाणेन उत्तरे दक्षिणे च परमाक्रांति बन्यते परमाक्रांत्याभ्यंतरे व्याप्तानि नक्षत्राण्येव राशिचक्र रूपेण कारणर रूपेण भगण रूपेण भचक्र रूपेण क्रांतिवृत्त रूपेण च प्राचीनैः स्वीकृतम् अतएव यस्य कक्षावृत्तं परमाल्पं तस्य भगणपूर्तिकालः स्वल्पः जस्य कक्षा वृत्तं महति वर्तते जस्य कक्षा महति वर्तते वृत्तं महद् वर्तते तस्य भगणपूर्तिकालः परमाधिकः अतएव चंद्रस्य कक्षा अतिलघ्वी वर्तते तथा च शनेः कक्षा अतिमहति वर्तते
अतएव शनेः भग्नपूर्ति कालः प्रायः 30 वर्षात्मकः मन्यते, तत्र चन्द्रस्य भग्नपूर्ति कालः मासात्मकः मन्यते। एवमेव इदम् अन्तरं तु विद्यते। राशिपदेन कि भग्नाश्रिताः शक्तिः वर्तते, भग्नाश्रिता शक्तिः पिण्डाश्रिता अपि भवति, अतएव परवर्ती काले गुरुत्वाकर्षण रूपेण अस्यैव सिद्धान्तस्य विकासो जातः। यदेवं कल्पते तर्हि भग्नस्य प्रत्येकस्यापि मन्दोच्चादीनां शीघ्रोच्चादीनां पातादीनामपि भग्नपूर्तिकाल एव कथ्यते। यद्यपि ग्रहकक्षावृत्तेः मन्दोच्चस्यापि पातस्यापि भोगो भवति, गतिर्भवति, परन्तु तस्य प्रमाणं तु केन रूपेण स्वीक्रियते? भग्नरूपेण स्वीक्रियते सापेक्षिकत्वात्। सर्वोपरि नक्षत्रकक्षा विद्यते, तस्यैव एकांशः सूर्यः। व्यक्तं जातं। वस्तुतः भग्नशब्देन नक्षत्राभिप्रायेण नक्षत्रसापेक्षत्वेन ग्रहाणां भोगकालस्यैव ग्रहणं भवति। अत्र जरियानयनं क्रियते, तर्हि किं भवति? कदाचित् ग्रहः तीव्रगत्या कदाचित् मन्दगत्या प्रचलति, तर्हि केन रूपेण मध्यमस्य ज्ञानं भवेत्? वेदेन जरा आचार्यैः भग्नादितः भग्नान्तं यावत् अर्थात् अश्विन्यादितः रेवत्यन्तं यावत् वा मेषादितः मीनान्तं यावत् वेदः कृतः। वेदेन कुत्रचित् परमाल्पा गति, कुत्रचित् परमाधिका गति समुपलब्धा। यत्र परमाल्पा गति उपलब्धा तत्र उच्चं कल्पितं, यत्र परमाधिका गतिरुपलब्धा तत्र नीचं कल्पितम्। एवं परमाल्पा गति यदि परमाल्पा गति परमाधिका गति तयोर योगार्धं मध्या गति मध्यमा गति तत्कालिकाभिप्रायेण भवति। एवमेव आप्राचीनैः आगम प्रमाणेन स्वकीय वेदेन च ग्रहस्य मध्यमा गति रवगता। यद्यपि उच्चस्य यदि उच्चं वर्तते तर्हि उच्चस्यापि चलनं भवति, नीचं वर्तते तर्हि नीचस्यापि चलनं भवति। एवमेव कम केन्द्रं प्रति कश्चित् ग्रहः चलति, अतैव शीघ्रोच्चमिति संज्ञा प्राचीनैः कृता। वस्तुतः शीघ्रोच्चस्य द्वितीयः भेदः वर्तते कि सूर्यात् यस्य अल्पा गतिः वर्तते तस्य शीघ्रोच्चं सूर्य एव, परन्तु बुध शुक्रयोः गतिः सूर्यादधिका वर्तते, अतएव तत्र स्वकीयत्वेन शीघ्रोच्चं कल्पितं तथा सूर्य एव मध्यः कल्पितः। अतः सर्वेषां शीघ्रोच्चं तु सूर्य एव। तो मन्दोच्चं एवं यस्मिन् वृत्ते भ्रमणं भवति द्वयोर्वृत्तयोर्योगेन सम्पातः सम्पद्यते, तदेव पात इत्यपि कथ्यते। अतः पातस्यापि भग्नः कल्पितः। तर्हि कथं पातस्थानं, कथं मन्दोच्चस्थानं, कथं शीघ्रोच्चम् इति भग्नेन साकं ग्रहभग्नेन साकम् एतेषां त्रयाणां कथं सम्बन्धो भवति तदपि विषयः अनेन सम्बद्धः एव। यथा निरूपयामि कि यथा कल्पकुदिनैः कल्पग्रहभग्नः, मया पूर्वं निरूपितमेव यत् मन्दोच्चस्थाने परमाल्पा गति, मन्दनीचस्थाने परमाधिका गति प्राचीनैरुपलब्धा वेदेन, प्राचीनै वेदेन उपलब्धा, परन्तु यदि तयोर् योगार्धं क्रियते तर्हि मध्यमा गति भवति। तो मध्यमगत्या यदि एतन्मितेन कालेन यदि भग्नपूर्तिः तर्हि एभिः वर्षैः किमिति, एवं क्रमेण कल्पगत भग्नाः पठिताः एतन्मितेन कालेन त्रयराशिकेन। एवं मध्यमग्रह कथम् आयाति वा मन्दोच्चादीनां ज्ञानं कथं क्रियते? तो कल्पकुदिरे यदि कल्पग्रहभग्नाः तर्हि अहर्गणेन किमिति? गतभग्नाः समायान्ति तथा भग्नशेषस्य अरस्यादिरूपेण कल्पनं क्रियते। एवमेव मध्यमग्रहः मन्दोच्चं पातः एते सर्वे वायवाः मध्यगत्या ज्ञायन्ते, परन्तु आगम प्रमाणं कथं गृहीतम्? तो प्रतिकालिक वेदेन भिन्ना भिन्ना मध्यमा गति समायाति। प्रतिकालिक वेदेन यदि भग्नादितः भग्नान्तं यावत् वेदः क्रियते तदा प्रतिकालिक मध्यमा गति भिन्ना भिन्ना भवति मन्दोच्चभेदेन।
मध्य भेदेन मध्यगते रंतरत्वात् अत्र आगम प्रमाणं प्राचीने स्वीकृतम्। द्वितीय पक्षः भवति कि मंदोच्च गति तो वर्ष शास्त्रे अपि नोपलभ्यते, तो वर्ष सत्य अपि मंदोच्च गति नोपलभ्यते, अतएव आगम प्रमाणं विना यत्ताकरणं न कर्तुं शक्यते। एवं शनेः भगवत्पूर्ति कालः त्रिंशत् वर्षात्मकः, प्रायः कश्चित् मानवः यदि ज्योतिषस्य ज्ञानं करोति तदनन्तरं यदि वेदादिकं करोति तदा केवल शनेः भगणादिता भगणान्तं यावत् समग्र वेदे त्रिंशत् वर्षादधिकः कालः समुपेक्षते, तत्रापि अन्तरं भवति। अतएव आगम प्रमाणं स्वीकृत्य भगणादीनां ग्रहणमपि भास्कर कालेऽपि कृतम्। मन्दोच्च पातादीनां गतिः अत्यल्पा भवति, अतएव मन्दोच्च गतिज्ञाने आगम प्रमाणस्यैव प्राधान्यं स्वीकृतम्। अत्र भगण शब्दः पारिभाषिकः वर्तते, द्वादश राशात्मकः भोगकालः भगण इति, तदपि सामान्य रूपेण प्रचलति। तत्र मन्दोच्च विषये कथ्यते कि किं नाम मन्दोच्चमिति, तो मन्दोच्च विषये वासना भाष्ये भास्करी विधानं समीचीनम् अस्ति कि यदा वेदेन यत्र यस्मिन् स्थाने ग्रहगतेः परमाल्पत्वं बिंबस्य परमाल्पत्वं तथा मंदकरणस्य आधिक्यं उपलभ्यते तत्र मंदोच्च स्थानं प्राप्तम्। एवमेव यत्र बिंबमानं सर्वाधिकं गति सर्वाधिका मंदकरणश्च सर्वाल्पः तत्र मंदनीच स्थानमिति कल्पितम्। परंतु यदा वेदः क्रियते तदा मंदोच्च भगण पूर्ति कालाभ्यंतरे मंदोच्च स्थानं पूर्वस्थानापेक्षया किंचित् पूर्वतो भवति, एवं बारं बारं वेदेन अवगता मंदोच्च गतिः। ग्रहगति विषये तत्र पूर्वं निरूपितं तरंत तारित्रः ध्रुवत्वे तत्र सृष्ट्वाभचक्रं कमलोद्भवेन ग्रहैः सहितः तद्भगणादि संस्थै शाश्वतभ्रमे भ्रमे विश्वसृजा नियुक्तं तरंत तारितः ध्रुवते ततोल्पगत्यन्द्रदिशग्नभश्चराः चरन्ति नीचोत्तरात्मवर्त्मसु। इत्यनेन नक्षत्रेण साकं ग्रहः पूर्वस्याम् उदितः प्रवाहगत्या भुवः स्वङ्गभ्रमणेन वा तौ ग्रहेण नक्षत्रेण साकं ग्रहः पश्चिमस्यां गन्तुं प्रवृत्तः, पुनः षष्ठीघटिकान्ते नक्षत्रं तु पूर्वस्थाने समायाते परन्तु ग्रहः स्वगत्या पूर्वतो भवति। एवमेव तयोरन्तरेण अवगता ग्रहस्य एकदिवसीया स्फुटा गति, एवं भगणान्तं यावत् वेदेन मन्दोच्चस्थाने परमाल्पा गति तथा मन्दनीचस्थाने परमाधिका गतिरुपलब्धा तयोर्योगार्धेन मध्यमा गतिश्च समुपलब्धा, एवमेव त्रैराशिकेन मध्यम गत्यानुरोधेन एतन्मितेन कारण यदि एतन्मिता गति तर्हि भंस प्रमाणे किमिति, तो भगणपूर्ति कालः समुपलब्धः। एवं यदि एकस्मिन् भगणपूर्ति काले यदि एतन्मितः कालः तर्हि कल्पकाले किमिति, तो कल्पगत भगणाश्च प्राचीनैः पठिताः। अयमेव सिद्धान्तः। परन्तु अत्रापि मया पूर्वमेव संकेतितं कि वस्तुतः प्रति कालभेदेन मन्दोच्च कालभेदेन तत्र गति गतौ अन्तरं दृश्यते, अतएव वारं वारं विभिन्न सिद्धान्ताः कर्णग्रन्थाश्च रचिताः। कथं पूर्वपठितांके अन्तरत्वात्, परन्तु सैद्धान्तिक दृष्ट्या यदि कल्पाभिप्रायिक मध्यमस्य निर्धारणं भवति अतएव तत्र अन्तरस्य प्रयोजनं न भवति, परन्तु कर्णग्रन्थकाले तु अत्र अन्तरं दृश्यते, अतएव कर्णग्रन्थेषु पठितांकेषु अन्तरं दृश्यते। तत्र मन्दोच्चस्य परिभाषा क्रियते कि मन्दोच्चं किं भवति, प्रतिवृत्ते ग्रहः प्रतिवृत्ते भ्रमति, प्रतिवृत्ते जरा भ्रमते तदैव मन्दोच्चांशाः प्राचीनैः उपलब्धाः वेदेन। मध्यकाले यन्त्राणां सूक्ष्मत्वं नासीत्, अतएव ग्रन्थाणां सूक्ष्मत्वाभावात् किं जातं, मन्दोच्चांशम् उपलभ्य मन्दोच्चांशम् उपलभ्य कुट्टकयुक्त्या मन्दोच्च गति साधिता। मन्दोच्चस्य ज्ञाने तु
मंदोच्छस्य ज्ञाने तो सूर्य चंद्रे और मंदोच्छ ज्ञानम तो केवल मंद फलानुरोधे न भवति, परंतु बुध शुक्रादि नाम तत्र किम क्रियते कि शीघ्र फलम विरोमे न संस्कृत्य। जदा मंद स्पष्ट ग्रह से ज्ञानम भवति तदा मंद गत्यानुरोधे न जत्र परमार्थ गतिर भवति तत्रैव मंदोच्छ स्थानम इति कल्प्यते। एवं वेदेन मंदोच्चस्यापि गतिरवगता, मंदोच्चस्य पूर्वा पूर्वा गतिर्भवति, तो ग्रह गति पूर्वा मंदोच्चस्यापि पूर्वा गतिर्भवति, परंतु पात पात गतिर विरोमा वर्तते, पात गति विरोमा वर्तते। कथम पातस्थानम अवगतम, तो वेदेन जदा जत्र दक्षिण पात दक्षिण विक्षेपः शून्यो भवति तदा प्रथम पातः, यदा उत्तर विक्षेपः शून्यत्वमेति तदा द्वितीय पातः। एवं पातस्यापि पातात् पातादितः पातांतं यावद् वेदेन पातात् पातादितः पातांतं यावद् वेदेन पूर्वस्थानात् किञ्चित् पश्चिमतो द्वितीय चक्रारंभे भवति इत्यनेन तयोरन्तरं विगणे अवगता पातस्य विभोमा गतिः। एवमेव भास्करादिभिः स्वकीय वेदेन तथा आगम प्रमाणेन च ग्रहभागणाः शीघ्रोच्चभागणाः पातभागणाः मंदोच्चभागणाश्च पठिताः। तत्र भास्करस्य प्रमाणम् अस्ति, यथा अत्र किञ्चित् तावत् निरूप्यते कि अर्क शुक्र बुध पर्यया विधे कोटि रहनि कोटि गुणितारादाब्धयः एत एव शनिजीव भूभुवां कीर्तिताश्च गणकैश्च वोच्चजाः। खाभ्र खाभ्र गगनामरेन्द्रिय क्षमाधराद्रि विषया हि मद्युते युग्म युग्म सरनागलोचन व्याल षड नव यमाश्विनो श्रिजः सिंधु सिंधुरनवाष्ट ओंक खसत् त्र्यंक सप्त शशिनो ग्यशिघ्रजाः। पंच पंच युग षट्कलोचन द्व्यवधि सद्गुणमिता गुरोर्मताः द्विनंद वेदांक गजाग्नि लोचन द्विशून्य शैलाः शीत शीघ्र पर्यायाः भुजंगनंदा द्विनगांक बाण सत्कृतेन्दवः सूर्य सुतस्य पर्यायाः खास्ताब्धयोस्ताक्ष गजेषु दिग्दीप दीपाब्धयो द्व्यंक यमारदाग्नयः सरेश्विभा त्र्यक्षरसा कुसागरा स्युः पूर्वगत्या तरणे मृदुत्वजा गजाष्टिभरगस्त्रिरदासिनः कुभृत् रसाश्विनः कुयद्विसरा क्रमर्तवः दिनं त्रिनन्दनागा युगकुञ्जरेशवो निशाकराद्यस्तगपातपर्ययाः। एवमेव विभिन्नग्रहाणां सूर्यादिक्रमेण भागणाः पठिताः। अत्र परिभाषिकशब्दानुरोधेन अत्र वर्गीकरणम् आचार्येण कृतम्। यथा अर्कः सूर्यः शुक्रः बुधश्च एतेषां कोटिगुणितारदाब्धयः भगणाः भवन्ति। एतेषां ये भगणाः सन्ति ते हि किं शनि जीव मंगलादीनां शीघ्रोत्त भगणा कथिता। तरी शीघ्रोत्त भगण से किम प्रयोजन वर्तते? वस्तुतः ग्रहस्य केंद्रम कुत्र वर्तते अस्मिन् विषये भास्करेण निरूपितम् कि भूमेर मध्ये खलु भवल्यस्यापि मध्यम जतस्यात् यस्मिन् वृत्ते भ्रमति खचरो नास्य मध्यम कुमध्ये भूस्थो द्रष्टा नहि भवरये मध्य तुल्यं प्रपश्येत् तस्मात् अज्ञै क्रियते तद्दोह फलं मध्य खेते इत्यनेन सुस्पष्टम् अस्ति। बुध शुक्रयोर् गति सूर्यापेक्षा अधिका वर्तते, अतएव बुध शुक्रयोः स्वकीय भगण एव शीघ्रोत्त भगण रूपेण तथा सूर्य भगणः बुध शुक्रयोः मध्यम भगण रूपेण स्वीकृतः। कथमिति अत्र प्रमाणं प्राप्यते कि सूर्यस्य आसन्नत्वात् बुध शुक्रौ अनुचरादिव दृश्येते, अतएव तयोः सूर्यभगणतुल्याः भगणाः कल्पिताः। परन्तु वास्तविकगत्या
वास्तविक गत्या बुध शुक्रयो सिघोत्र भगण एव सूर्य केंद्रिक भगण पूर्तिकाल इति वस्तुतः यदि जस्मिन् वृत्ते भ्रमति खचरो नास्य मध्यम कुमध्ये इति भास्करी प्रमाणम यदि भास्करी प्रमाणस्य यदि अनुशीलनम क्रियते तर्हि प्रतिभाति यत् वस्तुतः ग्रहणाम केंद्रम सूर्य केंद्रमेव सर्वे सूर्य केंद्रिकमेव भ्रमन्ते परन्तु यतस्तु भू केंद्रिकम परिणामनम विधाय भूपृष्ठियानयनम क्रियते तत्र हेतु वर्तते वयम् ततस्तु भूपृष्ठे निवसामः अतएव यदि कश्चित् भूपृष्ठात् निगरणं करोति तर्हि निश्चित रूपेण भूकेंद्रिकस्य अनयनस्य तथा पुनः पृष्ठि संस्कार द्वारा पृष्ठियानयनस्य प्रयोजनं भवति इदं वैशिष्ट्यं वर्तते प्रत्येकस्य भगणास्तु पठिता एव एते कल्प भगणाः तो यदि एकस्मिन् कल्पे यदि एतन्मिताः भगणाः प्राप्यन्ते तर्हि एकस्मिन् भगण पूर्तौ किमिति तर्हि एक भगण पूर्ति कालः समायाति तन्मानमपि कि वस्तुतः मन्दोच्च निष्पत्त्या प्रत्येक भगण पूर्ति कालः किञ्चित् अन्तरितो भवति न भवति साम्यम् मन्दोच्चात् मन्दोच्चं यावत् वेदेन तन्मध्यवर्ती भगण पूर्ति काले महदंतरम न भवति अतीव स्वल्पांतरम भवति परंतु प्रथम मन्दोच्चात् द्वितीय मन्दोच्चं यावत् यदि पुनः द्वितीय परे वेदः क्रियते तर्हि किञ्चित् अन्तरं दृश्यते एवमेव प्रत्येक ग्रहस्य भगण पूर्ति काले किञ्चित् अन्तरं दृश्यते कस्यचित् कक्षामानं वर्धते कस्यचित् क्षीयते त कक्षामानस्य वृद्ध्या गति न्यूना भवति कक्षामानस्य ह्रासेन गतिरधिका भवति अत्र गुरुत्वाकर्षण सिद्धान्तोऽपि प्रयुक्तो भवति परन्तु अस्माकं शास्त्रे नक्षत्राभिप्रायिकः भगणः पठितः अतेव महदन्तरं न भवति मेषाधिष्ठे सवितरि यो यो मासः प्रपूर्जिते स चान्द्रः चैत्रादिः स बीगेयः पूर्तिद्वितीयधिमासोऽन्त्यः अत्र अधिमासः प्रवर्तते कथम् तो सौर काल चंद्र कालयोर मध्ये जदा समन्वय क्रियते चंद्रस्तु अमांतादमांतम क्रमेण चंद्रमासः स्वानुरोधेन प्रचलति एवं संक्रमणानुरोधेन सौरमासः प्रचलति परंतु किं भवति कि एकस्मिन् चंद्रमासे प्रायः सार्ध एकोनत्रिंशत् दिवसाः भवन्ति तत्र सौरमासे सार्ध त्रिंशत् दिवसाः भवन्ति तयोरन्तरं प्रतिमासे वर्धते एकस्मिन् वर्षे प्रायः एकादश दिवसात्मकं अंतरम भवति प्रायः तृतीय तृतीय वर्षे अधिमास पातो भवति तो अधिमास पात द्वारा तयोः समन्वयः क्रियते जस्मिन् मासे रवि संक्रमणं न स्यात् जस्मिन् चंद्रमासे तदेव अधिमास इति अस्य प्रयोजनम् अधिमासाधिकारे सुस्पष्ट रूपेण विद्यते असंक्रांति मासो अधिमासः अधिमासानां संख्या पठिता एवं सावन दिनस्य परिभाषा वर्तते न्यून दिवसस्यापि अवम दिवसस्यापि संज्ञा प्राप्यते तथा चंद्र सावनयोरन्तरं अवम भवति वा अवमं भवति तस् उदयाद् उदयम् सावनमिति परिभाषा वर्तते उदयाद् उदयम् सावनम् परन्तु चंद्र तिथि किं भवति सौरचंद्रयोरन्तरं तिथि सूर्यात् चंद्रस्य अन्तरं एका तिथिर् भवति द्वारसांस प्रमाणेन प्रतिदिनं मध्य प्रमाणेन अन्तरं वर्धते सूर्यचंद्रयोः गत्यन्तरेण भाज्यते तर्हि तिथिमानम् आयाति परन्तु किं भवति तिथ्यन्त सूर्योदयोस्तु मध्ये सदैव तिष्ठत्वमावशेषम् अवम दिनं यावन्मितानि अवम दिनानि भवन्ति तासु तिथिषु सूर्योदयो न भवति जासु तिथिषु सूर्योदयो न भवति तासां तिथिनाम अवम वा छय तिथि इति संज्ञा क्रियते वेदोपलब्धाः सन्ति नक्षत्राभिप्रायकत्वेन निवेशत्वात् भगण इति कथ्यते परन्तु वस्तुगत्या नक्षत्रपुञ्जानुरोधेन सापेक्षिकत्वेन भगणपूर्तिर्भवति अयम् एकः विशेषः आचार्यैः कल्पानुरोधेन भगणाः पठिताः तत्र ग्रहाणां महायुगपूर्तिकाले ग्रहाणां भगणपूर्तिर्भवति निःशेषत्वमेति परन्तु मन्दोच्चपातादीनां भगणाः तु कल्पानुरोधेन निःशेषत्वं प्राप्नुवन्ति अतएव मन्दोच्चादीनां भगणाः केवलं कल्पाभिप्रायेण पठिताः वर्तन्ते मन्दोच्चादीनां भगणास्तु मानवैकजीवनेन वेदोपलब्धेन अवगतः न भवति अतएव भास्करेण कथितं कि वर्षशतैरपि मन्दोच्चभगणस्य उपलब्धिर्न भवति
परंतु जदा मन सूक्ष्म जंतुआनि नाशन तदा तथा सूर्यस्य भगण काल मध्यमत्वेन गृहीतः इत्यंतरं विद्यते। ब्रह्मणः अहनि ब्रह्मणः एकस्मिन् दिवसे प्रत्येक ग्रहस्य भगणः कल्पाभिप्रायेण पठिताः। वस्तुतः कल्पाभिप्रायिक भगणः कल्पाभिप्रायिक मध्यानुरोधेन पठिताः सन्ति। अयमेव विशेषः भारतीय सिद्धान्तस्य विद्यते। अन्यत्र सर्वत्र कर्णग्रन्थादिषु तात्कालिक दृष्ट्या गणनादिकं क्रियते, परंतु अस्माकं सिद्धान्तेषु कल्पदृष्ट्या क्रियते। इदं वैशिष्ट्यम् अस्ति।